नमस्ते प्रिय प्रेक्षकाः अत्र कल्याणवर्मणा रचितात् सारावली नामकात् ग्रन्थात् समुद्धृतः 18 अध्यायात् पञ्चग्रहयोगनिरूपणविषयः अहमत्र चर्चां करोमि। अत्र पञ्चग्रहयोगविषये आगताः ग्रहाः के भवन्ति इति भवन्तः जानन्तु। अत्र पञ्चग्रहयोगेषु प्रधानतया द्वौ पापग्रहौ आदित्य शनि पुनः त्रीणि शुभग्रहाणि च आगच्छन्ति। अत्र शुभग्रहाः के भवन्ति? शुभग्रहाः इन्दुः चन्द्रः, द्वौ आचार्यग्रहौ गुरुः शुक्रौ च आगताः भवन्ति। योगेस्मिन् जातः नरः कीदृशः भवति इति कल्याणवर्मा सविशदरूपेण अत्र प्रतिपादयति। भवन्तः श्लोकमिमम् आदौ पठन्तु। वाग्मीन्द्रजालरथः चलचित्तस्त्रीषु वल्लभो मदिमान् बहुशत्रुः विगतभयः रवीन्दुगुरुशुक्रभानुसुदैः। योगेस्मिन् जातः नरः वाग्मी भवति, सः वाक्कुशलः भवति, वाक्पटुः भवति इत्यर्थः। पुनः सः इन्द्रजालनिरतः भवति, सः इन्द्रजालनिरतः भवति, सः मायापटुः भवति इत्यर्थः। पुनः सः स्त्रीषु लोलचित्तः भवति, सः स्त्रीषु चञ्चलमनः भवति इत्यर्थः। पुनः सः वल्लभः भवति, वल्लभः इत्यस्य कुशलः समर्थः इत्यर्थः। पुनः सः मदिमान् भवति, मदिः अस्य अस्ति इति मदिमान्। मदि इति बुद्धिपर्यायवाचकः शब्दः भवति, मदिमान् इत्यस्य बुद्धिमान् इत्यर्थः। पुनः सः बहुशत्रुयुक्तः भवति, बहवः शत्रः यस्य सः बहुशत्रुः, अस्य जनस्य अनेक शत्रवः भवन्ति। पुनः सः विगतभयः भवति, यद्यपि अस्य अनेक शत्रवः विद्यन्ते तथापि सः भयचकितः न भवति, सः अधीरः एव वर्तते समाजे समूहे च। विगतं भयं यस्य सः विगतभयः। अत्र योगेस्मिन् समीचीनत्वम् असमीचीनत्वं च अस्माभिः अत्र द्रष्टुं शक्यन्ते। तथापि सुयोगेषु सुयोगरूपे एव अस्य योगस्य व्याख्यानं कर्तुं शक्यन्ते। धन्यवादः।